सुप्रभातं सर्वेभ्यो नमो नमः। अद्य वयं संस्कृत शिक्षणस्य द्वितीयः इकाई संस्कृत भाषा शिक्षणस्य महत्वम् उपयोगिता च अस्मिन् विषये अध्ययनं करिष्यामः। सर्वप्रथमं वयं पश्यामः परियोजनं किं, परियोजनस्य महत्वं किं, परियोजनस्य उद्देश्यं किं भवति। अस्मिन् विषये प्रथमं परियोजनस्य किं परिभाषा इत्यस्य कृते अध्ययनं कुर्मः। सर्वप्रथमं परियोजनम् अनुद्दिश्य मन्दो अपि न प्रवर्तते, अर्थात् परियोजनं विना मूर्ख व्यक्ति अपि कस्मिन् कार्ये परिवर्तितः न भवति। महत्वं विना कश्चित् अपि भाषायाः उद्देश्यं पूर्णं न जायते। संस्कृतभाषा भारतस्य एव न अपितु विश्वस्य प्राचीनतमा भाषा वर्तते। ईशापूर्व द्वितीयशताब्द्याम् इयं संस्कृतभाषा हिमालय पर्वततः विन्ध्याचल पर्वतपर्यन्तं विचार विनिमयस्य भाषा आसीत्। इदानीम् आधुनिकयुगे आङ्ग्लभाषायाः प्रभावो विद्यते। सङ्गणकयन्त्रस्य च युगो अयं। तर्हि मनसि प्रश्नः जायते यत् सम्प्रति युगे अस्मिन् संस्कृतभाषा शिक्षणस्य किं महत्वम् अस्ति, काश्च तस्य उपयोगिता वर्तते इत्यादि प्रश्नानां समाधानाय एतेषां प्रश्नानाम् उत्तराणि च अत्र वर्णनं क्रियते। सर्वप्रथमं वयं पश्यामः संस्कृतभाषा शिक्षणस्य महत्वस्य आधाराः कानि सन्ति। तेषु प्रथमम् आधारः अस्ति बौद्धिक विकासः। संस्कृतभाषा शिक्षणमाध्यमेन बौद्धिक विकासः कथं भवति। द्वितीयं मानसिक विकासः, तृतीय शैक्षणिक विकासः, चतुर्थ सांस्कृतिक विकासः, पंचमं धार्मिक प्रक्रियाणां ज्ञानं, षष्ठमः व्यावसायिक क्रियाणां बोधः, सप्तमं मनोविनोदः और अष्टमं कला विज्ञानं च। सर्वप्रथमम् एतेषां कर्मेण वयं पठिष्यामः। तो सर्वप्रथमं संस्कृत भाषा माध्यमेन बौद्धिक विकासः कथं जायते अस्मिन् विषये पठिष्यामः। तो कथ्यते संस्कृत भाषा विश्वस्य प्राचीनतम भाषा वर्तते। अस्यां भाषायाम् आदिकालात् आधुनिककालात् मानवबुद्ध्याः उत्पन्न समस्त विचाराणां संग्रह विद्यमानः वर्तते। सा संस्कृतभाषा वैदिक साहित्य, लौकिक साहित्य माध्यमेन मानव बुद्धेः पूर्ण विकास करणे सक्षमा वर्तते। वास्तवे अतिरिक्त भाषा शिक्षणे संस्कृत भाषायाः शिक्षणं शिक्षार्थिनां बौद्धिक विकासस्य कृते आधारः भवितुं शक्नोति। ज्ञान विज्ञान दृष्ट्या संस्कृतस्य साहित्यम् अत्यन्तं समृद्धं वर्तते। संस्कृत भाषायाः अध्ययनं निश्चित रूपेण अध्येतानां कृते लाभकारी भविष्यति। द्वितीय बिंदु अस्ति मानसिक विकासः। ये संस्कृत भाषा शिक्षण माध्यमेन मानसिक विकासः कथं भवति तस्मिन् विषये कथ्यते यत् संस्कृतस्य दर्शन साहित्ये मनुष्यस्य संकल्प विकल्पात्मक शक्तिं वर्धनाय सामर्थ्यम् अस्ति। यतोहि पूर्ण दर्शन शक्तेः आधारः एव वर्तते।
यदा वयं संस्कृते लिखिते आदर्शानां तेषां टीकानां च अध्ययनं कुर्मः तदा अस्माकं मन संकल्प विकल्प सृष्टिमाध्यमेन वीक्षितः भवति। तृतीय बिंदु शैक्षणिक विकासः। संस्कृत साहित्यं व्यापकं साहित्यं वर्तते। अस्यां भाषायां विचाराभिव्यक्ति व्यक्तेः सामर्थ्यं विद्यते। तादृशं सामर्थ्यं विश्वस्य कस्यापि भाषायां नास्ति। अत्र सूक्ष्मात् अपि सूक्ष्मतराणां विचाराणाम् अभिव्यक्ति अनया भाषया माध्यमेन जायते। अनेन सह अत्र उच्चारण व्यवस्था कारणात् विद्यार्थी भाषणे अपि प्रवीणतां प्राप्नोति। संस्कृत भाषायाः व्याकरणं साहित्यं पठनेन बालकस्य शैक्षणिक विकासः शीघ्रतया भवितुं शक्यते। चतुर्थिकाय अस्ति सांस्कृतिक विकासः। कथ्यते अस्माकं भारतदेशः संस्कृति प्रधान देशः वर्तते। भारतदेशः पुरातन सांस्कृतिक दृष्ट्या उदारता दृष्ट्या मानव दृष्ट्या च अनुपमो अस्ति। भारतीय संस्कृतेः समस्त गुणानां भण्डारगारः वर्तते इयं संस्कृत भाषा। यतोहि संस्कृत भाषा भारतस्य प्रान्तीय सीमासु आबद्धा नास्ति। अतः समस्त देशे समान सांस्कृतिक विचारधारायाः प्रचारः अनया माध्यमेन संभवं वर्तते। पंचमं धार्मिक प्रक्रियाणां ज्ञानम्। अस्माकं भारतीय समाजः धर्म प्रधान समाजः वर्तते। युगस्य समस्त प्राचीन धार्मिक क्रियाकलापाः संस्कृत साहित्ये सुरक्षितम् अस्ति। अतः धार्मिक प्रक्रियाणां ज्ञान प्राप्त्यर्थं संस्कृतस्य अध्ययनं परमावश्यकम् अस्ति। षष्ठं व्यावसायिक क्रियाणां बोधः। कथ्यते सम्प्रति अर्थ प्रधान युगः वर्तते। अतः अर्थकारी विद्यानाम् अति महत्त्वं वर्तते। संस्कृत माध्यमेन बहुविधानां व्यवसायानां बोधो जायते। यथा आयुर्वेदः, ज्योतिषः, कर्मकाण्डः, वास्तुशास्त्रं, हस्तलिपि एतादृशाः अर्थकारविषयाः संस्कृत अध्ययनेन सुगमतया अवबोधयितुं शक्यते। सप्तमं मनोविनोदः। कथ्यते संस्कृत भाषा शिक्षण माध्यमेन वयं मनोविनोदः अपि कर्तुं शक्यते। यथा संस्कृत भाषायाः अध्ययनं न केवलं ज्ञान विज्ञानस्य साधनम् अस्ति अपितु मनोविनोदस्य अपि उत्तमं साधनं वर्तते। संस्कृत साहित्ये सुभाषितानि, सूक्तयः, हास्यकथाः इत्यादीनां सर्वेषां भण्डारगारं संस्कृते विद्यमानः वर्तते। येन अध्ययनेन सह पर्याप्तं मनोरञ्जनम् अपि कर्तुं शक्यते। यथा नीतिकारः कथ्यते यत् काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन। अर्थात् कि बुद्धिमान जनानां समय संस्कृते काव्यशास्त्र द्वारा मनोरञ्जनं कृत्वा व्यतीतो भवति। तथा मूर्खजनाः स्वकालं व्यसने निद्रया कलहेन च व्यतीतं कुर्वन्ति। हितोपदेशः, पंचतन्त्रम् इत्यादि ग्रन्थानां कथामाध्यमेन अध्ययनेन सह मनोरञ्जनमपि भवति। अष्टमम् अन्तिमं च कलाविज्ञानं च। कलाविज्ञान दृष्ट्या अपि संस्कृतसाहित्यस्य अध्ययनम् आवश्यकम् अस्ति। नाट्यकला, नृत्यकला, सङ्गीतकला इत्यादि कलाविषये संस्कृत साहित्येन प्रकाशनं दीयते। एतादृशानां कलानां सूक्ष्म ज्ञानाय संस्कृतभाषायां लिखितप्राचीनग्रन्थानाम् अध्ययनं परमावश्यकं वर्तते। एतदतिरिक्तं संस्कृतभाषायाः अध्येताः स्वकाव्यनिर्माणकलायाः
विकासं कर्तुं शक्नोति। यतोहि संस्कृत साहित्यम् अस्मिन् विषये पूर्णसामग्रीं प्रस्तौति। नाट्यकलादृष्ट्या भरतमुनि महोदयस्य नाट्यशास्त्रं कलादृष्ट्या च वात्सायन महोदयस्य कामसूत्रम् इत्यादि ग्रन्थाः संस्कृतभाषायाः विद्यमानाः सन्ति। अग्रे वयं पठिष्यामः संस्कृतस्य साहित्यिक महत्त्वं किम् अस्ति। तो सर्वप्रथम वयं पश्यामः भारतस्य प्रसिद्धि द्वे। भारत की जो प्रसिद्धि बताई है वो दो बताई है, संस्कृति तथा। भारतस्य प्रसिद्धि द्वे संस्कृति तथा। संस्कृति संस्कृताश्रिता वर्तते। संस्कृत भाषा भारतीय संस्कृतेः आत्मा वर्तते। अतः भारतीय संस्कृतेः मूल स्रोतः संस्कृत भाषा एव अस्ति। उक्तमपि सा प्रथमा विश्ववाराः अस्माकं परम्परागत षोडश संस्काराः अद्यापि संस्कृत माध्यमेन एव सम्पन्नो जायते। यथा पूजा पाठ, देवार्चनम, यज्ञ होमः, आशीर्वचनम यथा चिरंजीवी भव, आयुष्मती भव, नमस्कारः, प्रणमामः, अभिवादनम इत्यादि सर्वे भारतीय संस्कृतेः धरोहराणि वर्तन्ते। संस्कृत साहित्ये अस्माकं समाज व्यवस्थायाः स्पष्ट वर्णनं विद्यते। प्रजातंत्रीय व्यवस्था, वर्णाश्रम व्यवस्था, ब्रह्मचर्य, गृहस्थ, वानप्रस्थ, संन्यासाश्रम। अस्मिन् विषये डॉक्टर राजेंद्र प्रसाद महोदय उक्तं यत् संस्कृतस्य मूल आधाराः आध्यात्मिकाः सन्ति। ये भारतस्य विश्वाय अद्भुताः सन्ति। डॉक्टर राजेंद्र प्रसाद महोदयेन उक्तं संस्कृत भाषा देशस्य संस्कृतिः धर्म साहित्येन सह घनिष्ठः सम्बन्धः वर्तते। संस्कृत विना देशस्य सांस्कृतिक साहित्यिक भाषायाः वैभवम् अर्थहीनः इव प्रतीयते। संस्कृत शिक्षायाः विशिष्ट महत्त्वं वर्तते। राष्ट्रीय संस्कृत शिक्षा सम्मेलने दिनांक 14 अक्टूबर मासे 1978 तमे वर्षे उद्घाटन भाषणे भूतपूर्व उपराष्ट्रपति बी.डी. जत्ति महोदयेन संस्कृतस्य महत्त्वं विषये उक्तं यत् संस्कृते भारते पुरातन विचाराणां संवाहिका, शैक्षणिक सांस्कृतिक परंपरायां संरक्षिका अस्ति। संसारस्य प्राचीनतम भाषात्वात् संस्कृतस्य विश्वे विशिष्टस्थानं वर्तते। संस्कृतस्य भारतस्य भावात्मक एकतायां विकासे महत्वपूर्ण योगदानं ददाति। अग्रे द्वितीय इकाई अस्ति संस्कृतस्य साहित्यिक महत्त्वं किम्। कथ्यते साहित्यं समाजस्य दर्पणं भवति। समाजं साहित्ये दर्शयितुं शक्यते। संस्कृते लिखितग्रन्थाः समस्त विश्वज्ञानस्य अक्षयः भण्डारगारः वर्तते। संस्कृत साहित्ये धर्म, नीति, आचार, विचार, दर्शन, व्याकरण, ज्योतिष, समाज, राजनीति इत्यादीनां विषयाणाम् उपरि विस्तृत रूपेण पाठ्य सामग्री वर्तते। संस्कृत साहित्ये कालिदासः, दण्डी, भासः, माघः, भवभूतिः इत्यादयः साहित्यकाराः अभवन्। ये विश्व साहित्ये अनुपमं स्थानं वर्तते। अस्मिन् प्रकारेण व्याकरण क्षेत्रे पाणिनि महोदयः अष्टाध्यायी, महर्षि पतंजलि महोदयस्य महाभाष्यं, यास्काचार्यस्य निरुक्तं सर्वमान्याः ग्रन्थाः सन्ति।
गीतायाः कर्मण्यवाधिकारस्ते मा फलेषु कदाचन इति उपदेशः देशकाल संप्रदाय भेदेन परे अस्ति। राजनीतिक दृष्टया कौटिल्य महोदय से अर्थशास्त्रम नाम विशेष रूपेण उल्लेखनीयो मन्यते। संस्कृत साहित्ये नवरसाः अलंकाराः शब्दाः गुणाः ओजः प्रसाद माधुर्य इति सर्वेषां विधानां समावेशः वर्तन्ते। श्री आर के दास महोदय उक्तम संस्कृत केवलं पंडितानां कर्मकाण्डिनाम् एव भाषा नास्ति अपितु संस्कृतस्य कृते अधिकं महत्वं दातव्यम्। संपूर्ण साहित्य रूपेण स्वीकृत्यं संपूर्ण समग्र साहित्य रूपेण द्रष्टव्य। अत्र प्रत्येक मानवीय क्रियाकलापानां चित्रणं वर्तते तथा कविता दर्शने च समृद्धियन् नवीन बौद्धिक प्रयत्नेभ्यः प्रेरित करणस्य प्रोत्साहित करणस्य च योग्यता भी अस्ति। संस्कृतं श्रेष्ठ साहित्य से भंडारगारः तु अस्ति एव अनेन सह विस्तृत वैज्ञानिक साहित्ये बहु मूल्यसार गर्भित भंडारगारः अपि अत्र निहितं वर्तते। यस्मिन् काले पाश्चात्य सभ्यता शेषवा अवस्थायाम् आसीत् तस्मिन् काले भारतदेशे वेदानाम् उपनिषदानां रचनाः अभवन्। ये वेदाः ज्ञानवृक्षाः आसन् यद्यः ज्ञानस्य विज्ञानस्य दर्शनस्य च अनेकानां शाखानां जन्म अभवत्। दर्शनस्य उच्च स्तरीय आध्यात्मिकं चिन्तनम् अत्र निहितं वर्तते यथा वसुधैव कुटुम्बकं सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखे भाग् भवेत् इत्यादयः अन्तर्राष्ट्रीयाः सद्भावना अत्र संस्कृत भाषायां विद्यते। अग्रे संस्कृत भाषायाः उपयोगिता का। अस्मिन् युगे वैज्ञानिक युगे विज्ञानस्य युगं संगणकस्य युगम् अस्ति। तो तर्हि संस्कृत भाषायाः का उपयोगिता अस्मिन् विषये जानीमः। संस्कृत भाषा वैज्ञानिकी भाषा वर्तते। संस्कृतस्य व्याकरणं मनोवैज्ञानिकं विश्वप्रसिद्धं च वर्तते। संस्कृत व्याकरणं संगणक यंत्रस्य कृते बहु उपयोगी अनुकूला च वर्तते। अतः संस्कृतस्य संगणकस्य कृते अपि उपयोगिता अस्ति। संस्कृतम् अस्माकं पूर्वजनानां धरोहरं वर्तते। इयं संस्कृत भाषा संसारस्य प्राचीनतमा भाषा अस्ति। संस्कृतस्य ग्रन्थरचनाः अस्माकं सर्वविध प्राचीन वैभवं दर्शयन्ते। संस्कृत भाषायां भारतस्य प्राचीन वैभवपूर्ण गौरवपूर्ण इतिहासः सुरक्षितः वर्तते। संस्कृत विना अस्माकं इतिहासः विस्मृतः भविष्यति। अस्माकं वैभवपूर्णः अतीतः स्वपन् इव नष्टं भवितुं जायते शक्यते। अतः संस्कृत भाषायाः उपयोगिता वर्तते। ज्ञानं विज्ञानं समाजशास्त्रं दर्शनं चिकित्साशास्त्रं गणितं ज्योतिषम् इत्यादयः सर्वे सामाजिकाः राजनैतिकाः वैज्ञानिकाः ग्रन्थाः संस्कृत भाषायां सन्ति। यदि संस्कृतस्य अध्ययनं न भवति तर्हि एतेषां ग्रन्थानाम् अस्तित्वः समाप्तः भवितुं शक्यते। अस्माकं जीवने जन्मतः मृत्युपर्यन्तं षोडश संस्काराः संस्कृत भाषा माध्यमेन एव सम्पन्नो भवति। अस्माकं धार्मिक कार्याणि संस्कृत माध्यमेन भवन्ति। अतः संस्कृत पठनम् आवश्यकम्। संस्कृते आत्मकल्याणस्य उदात्त भावनायाः
विकासः भवति। प्राचीन शिलालेखः ताम्रपत्राणि संस्कृतभाषायां लिखितम् अस्ति। एतेषां कृते संस्कृत अध्ययनस्य उपयोगिता वर्तते। अस्माकं सर्वे धार्मिक ग्रन्थाः संस्कृते एव सन्ति। संस्कृतभाषायां विश्वस्तरीय उत्कृष्ट काव्य ग्रंथाः सन्ति। एतेषां सौन्दर्यानुभूतैः भावानुभूतैः संस्कृतस्य उपयोगिता वर्तते। भारतस्य प्रत्येक प्रान्तस्य सम्पर्कभाषारूपे संस्कृतस्य उपयोगं कर्तुं शक्यते। एतत् संस्कृतं समस्त भारतीयानां कृते आदरणीयम् अस्ति। भविष्ये संस्कृत केन्द्रस्य राज्य सर्वकारस्य भाषा अपि भवितुं शक्नोति। अतः अस्य अध्ययनस्य महती उपयोगिता अस्माकं जीवने अस्ति। संस्कृत आयुर्वेदः, ज्योतिषः, धर्म कर्मकाण्डः, महत्वं संस्कृत अध्यापकः इत्यादि सर्वेषां कृते संस्कृत ज्ञानस्य आवश्यकता अस्ति। अतः इदं संस्कृतम् अर्थकारी अपि अस्ति। अर्थात् अस्य संस्कृतभाषायाः माध्यमेन धनागमः अपि भवति। संस्कृते उत्तरभारतस्य सर्वेषां प्रचलिता भाषाणां जननी वर्तते। एतासु भाषासु संभवतः 75 संख्यकाः शब्दाः संस्कृतस्य सन्ति। संस्कृत माध्यमेन एव एताः भाषाः समृद्धाः भवन्ति। दक्षिण भारतस्य भाषासु अपि संस्कृतस्य अधिकानां शब्दानां प्रयोगः भवति। अतः संस्कृतस्य अध्ययनम् उपयोगी वर्तते। इत्थं वर्तमान परिस्थितिषु अपि संस्कृतस्य अध्ययनम् अति उपयोगी वर्तते। तो इसके साथ ही हमारी जो संस्कृत शिक्षण की जो द्वितीय इकाई है वो संपन्न होती है। धन्यवाद।